नमः सर्वेभ्यः। अस्माकं योगनिष्ठजीवनम् इति वर्गे भवतां सर्वेषां स्वागतम्। अत्र लोके सर्वे जनाः दर्शनशास्त्रं ज्ञातुम् इच्छन्ति। इत्युक्ते प्रायेण भारतदेशे कथमस्ति इति चेत् यदा वार्धक्यं भवति तदानीं दर्शनशास्त्रस्य अध्ययनम् अपेक्षितम् इति तादृशव्यवहारः अस्ति। परन्तु इदानीं दर्शनशास्त्रम् इति यद्वयं वदामः तद् कीदृशं भवेत्, दर्शनशास्त्रं कीदृशं भवेत्। अत्र दर्शनशास्त्रम् इति यद्वयं वदामः तत्तु सम्पूर्णं भवेत्। अपि च तद् अस्माकं जीवनस्य प्रत्येकं क्षेत्रे, प्रत्येकस्मिन् क्षेत्रे अस्माकं मार्गदर्शनं तेन दर्शनशास्त्रेण करणीयम्। तादृशदर्शनशास्त्रमेव सम्पूर्णं भवति। इत्युक्ते किमपि तत्र दर्शनशास्त्रे बहु किमपि उच्यते, एवमेवमेवमेवमेवं, परन्तु तस्य व्यवहारे आनयनं कथम् इति न वदति चेत् न कोऽपि लाभः खलु। तर्हि भावजडतां विना, वितौट् डाग्मास्, भावजडतां विना, अन्धविश्वासं विना सम्पूर्णतया एकस्मिन् दर्शनशास्त्रे सम्पूर्णता भवेत्। तस्मिन् युक्तिः, तर्कः अपि भवेत्। तर्कशीलस्य आधारेण, तर्कशीलतायाः आधारेण तद् दर्शनशास्त्रं भवेत्। इदानीन्तनकाले अथवा बहुभ्यः दिनेभ्यः पूर्वमपि लोके व्यवहारः कथमस्ति इति चेत् तत्र रिलीजियन् इति वयं वदामः तत्र बहु किमपि यद् उच्यते तत्र तर्कः न भवति। इत्युक्ते मम पूर्वजः एवं, मम पूर्वजेन एवं कृतम् इति कृत्वा अहमपि एवमेव करोमि, किमर्थं करणीयम् इति वयं पृच्छामः चेत् तस्य उत्तरं न लभ्यते। न तथा न प्रष्टव्यम् इति वदन्ति। तदेव तत्र डाग्मा इति वदामः खलु। इत्युक्ते तत्र तर्कः अस्ति वा इति वयं पृच्छामः चेत् तत्र अस्माकं ज्येष्ठाः कुपिताः भवन्ति। किमर्थम् एवं पृच्छति, न प्रष्टव्यं, तथा न प्रष्टव्यं, मम मातृभिः एवं कृतं, मम पितृभिः एवं कृतम् इति कृत्वा मया अपि क्रियते, भवान् अपि करोतु इति तथा व्यवहारः अस्ति। परन्तु तत् समीचीनं वा, तादृशव्यवहारः समीचीनं वा, तत्र तर्कयुक्तः अस्ति वा। इदानीं जगति बहूनि शास्त्राणि सन्ति, परन्तु तत्र सर्वत्र अस्माकं जीवनस्य मार्गदर्शनं तैः सर्वैः दर्शनशास्त्रैः अस्माकं मार्गदर्शनं कर्तुं शक्यते वा इति प्रश्नः। तर्हि कीदृशदर्शनशास्त्रम् अस्माभिः स्वीकर्तव्यम् इति चेत् यत्र दोषाः न भवेयुः, अपि च अस्माकं जीवनस्य प्रत्येकस्मिन् क्षेत्रे यत्किमपि क्षेत्रं भवतु नाम तत्र अस्माकं मार्गदर्शनं तेन शास्त्रेण अवश्यं करणीयम्, अपि च तर्कयुक्तमपि भवेत्। तर्हि इदानीम् अस्माकं सामान्यतया अस्माकं मनसि एतादृशप्रश्नाः आयान्ति। इत्युक्ते अहं कः, इदं जगत् किम् अस्ति, अस्माकं तत्र लोके अस्माकं व्यवहारः कथं भवेत्, अत्र व्यक्तिगतरूपेण अस्माभिः कथं व्यवहर्तव्यं, सामूहिकरूपेण कथं व्यवहर्तव्यम्, अस्माकं जीवनस्य लक्ष्यं किम् इति एतादृशप्रश्नाः सर्वेषां कदाचित् भवति। कदाचित् यौवनकाले भवति, कदाचित् वार्धक्यसमये भवति, अथवा कदाचित् अन्यस्मिन् समये अपि भवितुमर्हति। एतादृशप्रश्नानाम् उत्तरं येन शास्त्रेण दातुं शक्यते तादृशशास्त्रमेव सम्पूर्णं भवति। इत्युक्ते तस्मिन् शास्त्रे कलायाः विषये अपि वक्तव्यं, कीदृशकला अस्माभिः स्वीकर्तव्या, विज्ञानस्य विषये अपि वक्तव्यं, साहित्यस्य विषये, लिटरेचर् इत्यस्मिन् विषये अपि वक्तव्यम्, इतिहासस्य विषये वक्तव्यं, तत्र ऑन्टोलॉजी विज्ञानस्य विषये वक्तव्यं, कॉस्मोलॉजी तत्र ब्रह्माण्डीयविज्ञानस्य विषये वक्तव्यम्, अपि च एपिस्टेमोलॉजी इत्युक्ते अत्र ज्ञानस्य विज्ञानं
ज्ञानं कथं भवति इति अपि वक्तव्यम्। एतत् सर्वं वक्तव्यम्। इदानीम् अत्र योगशास्त्रम् इति वयं वदामः, तत्र एतेषां सर्वेषां विवरणं वर्तते, एतेषां सम्यक्तया अवगमनमपि वर्तते। अस्माकं जीवने एतेषां व्यवहारः, एतेषु क्षेत्रेषु व्यवहारः कथं भवेत् इत्यपि अस्माकं मार्गदर्शनं भवति। अन्यस्मिन् शास्त्रे एवमस्ति इति वयं न पश्यामः। अन्येषु दर्शनशास्त्रेषु बहु किमपि तत्र उच्यते, परन्तु व्यवहारे कथम् आनयनम् इति मार्गदर्शनं न भवति। परन्तु अत्र योगदर्शने सम्पूर्णतया तत्र व्यवहारे प्रत्येकस्मिन् क्षेत्रे अस्माकं व्यवहारः कथं भवेत् इति सम्यक्तया अत्र उच्यते। तर्हि अन्यस्मिन् शास्त्रे वयं पृच्छामः चेत् जगति अस्माकं मनुष्यस्य व्यवहारः कथं भवेत् इति वयं पृच्छामः चेत् प्रायेण सम्यक्तया सम्पूर्णतया उत्तरं न लभ्यते। अपि च कलायाः विषये प्रश्नं पृच्छामः चेत् तेषाम् उत्तरं प्रायेण न भवति। ते वदन्ति कलायाः प्राधान्यं नास्ति, अथवा दर्शनशास्त्रे कलायाः विषये किमपि न उच्यते इति ते वदन्ति। अथवा सङ्गीतस्य विषये पृच्छामः चेत् तत्र कीदृशं सङ्गीतं सम्यक् भवति, उचितं भवति इति वयं पृच्छामः। यद् मानवस्य वर्धनार्थम्, अस्माकम् आध्यात्मिकवर्धनार्थम् अपेक्षितम् इति एवं सर्वं वयं पृच्छामः चेत् तत्र किमपि उत्तरं न लभ्यते। यतोहि तेषु शास्त्रेषु एतादृशविषयाणां विवरणं नास्ति। यतोहि ते चिन्तयन्ति एतेषाम् आवश्यकता नास्ति, अथवा तेषाम् अवधानम् अन्यत्र एव भवति। परन्तु अत्र योगदर्शने तथा नास्ति। अत्र प्रत्येकस्मिन् क्षेत्रे अस्माकं व्यवहारः कथं भवेत् इति अस्य विवरणम् अवश्यं लभ्यते। प्रत्येकस्मिन् क्षणे अस्माकं व्यवहारः कथं भवेत् इति केवलं योगदर्शने सम्यक्तया अत्र उत्तरं, स्पष्टरीत्या उत्तरं दीयते। न एकः विषयः, परन्तु जीवनस्य प्रत्येकं क्षेत्रं वयं स्वीकुर्मः चेत् तत्र योगस्य सम्बन्धः तु अवश्यमेव भवति। तर्हि अपि च तत्र योगस्य सार्वत्रिकः व्यवहारः अस्ति। इत्युक्ते तत्र वसुदैव कुटुम्बकम् इति यद् वयं वदामः, तदाधारेण अत्र यत्किमपि उच्यते तदाधारेण एव भवति। सार्वत्रिक व्यवहारः इत्युक्ते सर्वे जनाः, सर्वेषां जनानां योगस्य एप्लिकबिलिटि भवति, विनियोगः भवति। यः कोऽपि भवतु मनुष्यः योगदर्शनं स्वीकृत्य व्यवहर्तुं शक्यते। इत्युक्ते केवलं भारतीयानाम् एव योगदर्शनम् अस्ति, अमेरिकदेशीयानां योगदर्शनं नास्ति इति तथा नास्ति। यः कोऽपि भवतु लोके, यः मनुष्यः अस्ति, यस्य मानवशरीरम् अस्ति, अपि च यस्य मनः अस्ति, तस्य कृते योगदर्शनशास्त्रस्य अवश्यमेव भवति। अवश्यमेव विनियोगं कर्तुं शक्यते। स्पष्टतया सर्वम् अत्र उच्यते। अतः अत्र योगदर्शनशास्त्रम् इति यदस्ति तत् सम्पूर्णमस्ति। तत् सम्पूर्णम् अस्ति वा न वा इति कथं जानीमः इति चेत् यदा वयं तस्य पालनं कुर्मः जीवने, तदानीमेव अवगन्तुं शक्नुमः, अत्र प्रत्येकस्मिन् क्षेत्रे कथं व्यवहारः भवेत् इत्यत्र सम्पूर्णतया विवरणं दत्तमस्ति। केवलम् अस्माकं तत्र कश्चन श्रमः अपेक्षितः अस्ति, तद् अवगमनार्थं, तत् पठनार्थं। यद् अस्माकं वर्गेषु यद् वयं पठामः तत्र क्षणैः अग्रे गत्वा वयं तत्र अस्माकं व्यवहारः कथं भवेत् इत्यस्मिन् विषये विस्तृततया चर्चां कुर्मः। इत्युक्ते तत्र इत्युक्ते प्रायेण मनुष्येषु पशुधर्मः वर्तते। तर्हि पशुवृत्तयः मनुष्येषु पशुवृत्तयः वर्तन्ते। तर्हि तेषाम् अथवा तासां वृत्तीनां चैनलैस् अथवा कथं तत्र चैनलैस् कृत्वा परमपुरुषं प्रति वयं लक्ष्यीकर्तुं शक्नुमः। इत्युक्ते तत्र पशुधर्मः तु सर्वेषां वर्तते, परन्तु प्रथमतया अवगमनम् अपेक्षितं यद् मयि पशुधर्मः वर्तते इति अवगमनम् अपेक्षितमस्ति। यदा अवगमनं भवति तदानीं
एतादृशपशुधर्मः यः अस्ति तं धर्मम् अन्यत्र परमपुरुषं प्रति यदा वयं प्रेषयामः तदानीं किं भवति इति चेत् वयं स्वयं देवः भवितुम् अर्हामः, अस्माकं जीवनम् उत्तमं भवति, अपि च अस्माकं जीवनस्य लक्ष्यमपि वयं साधयितुं शक्नुमः। तदर्थमेव अत्र परमपुरुषं प्रति गन्तव्यं चेत् तदर्थं साधना अपेक्षिता। प्रत्येकस्मिन् वर्गे साधनायाः विषये वयं चर्चां कुर्मः, परन्तु तस्य प्राधान्यं वयम् अवगच्छामः वा न वा इति प्रश्नः अस्ति। यद्यपि बहुवारम् अस्माभिः उच्यते, परन्तु तद् वयं सम्पूर्णतया अवगच्छामः वा न वा इति प्रश्नः भवति। तदर्थं यैः अस्माकं शिबिरं प्रति यैः आगतं ते तु साधना इत्युक्ते का इति अवगन्तुं शक्नुवन्ति, परन्तु ये एतावता न ज्ञातवन्तः तैः अवश्यमेव डिसेम्बर् मासे अवश्यं शिबिरं प्रति आगन्तव्यम्। आगत्वा तत्र साधना इति कथमस्ति तस्य शिक्षणम् अवश्यं स्वीकर्तव्यम् इति अत्र उक्त्वा इदानीम् अग्रे वयं किञ्चित् अग्रे गच्छामः। भगिनी, अस्माकम् एकः प्रश्नः अस्ति, योगदर्शनशास्त्र इति पतञ्जलियोगसूत्रम् इति इङ्गितमस्ति? पतञ्जलियोगसूत्रम् इति साक्षात् नास्ति, परन्तु तत्र पतञ्जलियोगसूत्रे यद्यद् चर्चितमस्ति तत्सर्वम् अत्र भवति। इत्युक्ते अत्र प्राचीनकालात् योगः इत्युक्ते पतञ्जलिना योगः इति न निर्मितम् अथवा अन्वेषितं खलु। योगः इति बहुकालात् वर्तते योगशास्त्रम् इति। तत्र पतञ्जलियोगसूत्रे अष्टाङ्गयोगः इति यद् तैः उच्यते तदपि अत्र अस्ति। योगदर्शनशास्त्रम् इति इत्युक्ते पतञ्जलियोगसूत्रेषु यदस्ति तदपि अत्र अस्ति, इत्युक्ते तदेव तत्र योगदर्शनशास्त्रम् इति एवं वदामि। योगः इत्युक्ते प्राचीनकालात् यः योगः इति स्वीकृतः अस्ति तदेव योगः इति वक्तुं शक्यते। इत्युक्ते अस्माकं ऋषयः मुनयः ये आसन्, ये तेषां किम् अभ्यासद्वारा योगः साधना इति यद् तैः प्राप्तं तदेव अत्रापि मया इङ्गितमस्ति योगः इत्यनेन। अस्तु, कैः उच्यते पतञ्जलियोगसूत्रम् इति वेदेषु आदौ अस्ति? वेदेषु अपि योगः इति किं इतिहासे अस्ति पतञ्जलियोगसूत्रं वेदेभ्यः आदौ अस्ति। इत्युक्ते अतः historically Patanjali is first, then comes Veda. Patanjali is first, then comes Veda. कैः उक्तं तथा? कैः उक्तं तथा? अहं यत् पतञ्जलियोगसूत्रम् इति कश्चन पाठितवान्। अस्माकं योग क्लास् अस्ति, तत्र एकमेकं सूत्रं कृतवन्तः। तस्य इति विवरणमस्ति पतञ्जलियोगसूत्रं। सः उक्तवान् कथम् इति वेदे आदौ अस्ति। प्रथमं न शृणोमि तस्य कानि प्रमाणानि सन्ति। पतञ्जलियोगसूत्रं वेदेभ्यः आदौ अस्ति उक्तवान्। इत्युक्ते तस्य विषये अहं न जानामि। इत्युक्ते पतञ्जलियोगसूत्रं प्रथममासीत्, तदनन्तरं वेदः अस्ति इति यद् भवती वदति तस्य विषये अहं न जानामि। तस्य प्रमाणं किम् इति न जानामि अत्र। परन्तु अत्र किं वक्तुम् इच्छामि इति चेत् अस्माकं यद् योगदर्शनशास्त्रम् इति यदस्ति तत्र पतञ्जलियोगसूत्रेषु यद्यदस्ति तदस्ति तस्य अपेक्षया इतोपि अधिकमपि अस्ति। अत्र सम्पूर्णतया अस्ति। योगशास्त्रे कलायाः विषये नास्ति। तत्र बहु किमपि उच्यते पतञ्जलियोगसूत्रे, परन्तु जीवने तस्य व्यवहारे तस्य आनयनं कथम् इति तैः न उक्तम्। एवमेवम् इति वदति, परन्तु तस्य जीवने आनयनं कथम् इति तैः न उक्तं। तर्हि अत्र यद् योगशास्त्रं वयं पठामः तत्तु सम्पूर्णमस्ति।
तत्र जीवनस्य प्रत्येकं क्षेत्रं तस्मिन् अन्तर्भूतं वर्तते इति तावदहं वक्तुं शक्नोमि। तत्र पतञ्जलियोगसूत्रस्य अपि वेदस्य सम्बन्धः कः इति तस्य विषये अहं न जानामि, अपि च अत्र अस्माकं कृते तस्य विषये आवश्यकता अपि नास्ति, यतोहि यद् अपेक्षितम् अस्माकं कृते तत् सर्वम् अत्र एव लभ्यते। अपि च भगिनी भवत्या पूर्वस्मिन् वर्गे ज्ञानम् अपि च भक्तिः टु विङ्ग्स् आफ् अ बर्ड् इति उक्तवती खलु। तस्मिन् समये ज्ञानम् इत्यस्य कः अर्थः विवक्षितः अर्थः भवत्या? आत्मज्ञान इति तत्त्वज्ञानम् इति ज्ञानम् इत्युक्ते किम्? आत्मज्ञानम्, पराज्ञानमिति वा? ओके ओके, तावदेव इङ्गितं खलु। ओके भगिनी, अस्तु। तर्हि इतोपि प्रश्नः अस्ति वा भगिनी? न भगिनि। अस्तु अस्तु अस्तु, तर्हि अग्रे गच्छामः। तत्र मम स्क्रीन् दृश्यते वा? आं दृश्यते भगिनि। अस्तु, तर्हि किं विजया भगिनी पठितुमिच्छति वा? आं महोदय। अत्र ब्रह्म बहुलानाम् एतदेव खलु? महोदय? आम् आं भगिनि, तदेव। ब्रह्म बहुलानाम् अणुचैतन्यानां परमं बहुलम् इत्यतः तत् समग्रतया चैतन्यम् इति उच्यते। पूर्वं दर्शितं यत् प्रत्येकम् अणुचैतन्यं कारणरहितम् अस्ति इति, तथैव ब्रह्म अपि यत् सर्वेषाम् अणुचैतन्यानां बहुलमस्ति तत् अनन्तमेव भवितुमर्हति। यदा अणुचैतन्यानां बहुलता अनन्ता भवति, अतः अणुचैतन्यानां संख्या अनन्ता भवेत्। अत्र प्रश्नः उदेति यत् कथं ब्रह्म सर्वेषाम् अणुचैतन्यानां बहुगुणम् अभवत्? किं ब्रह्मणः पूर्वम् अणुचैतन्यानाम् अनन्तसंख्या आसीत्, उत ब्रह्म स्वम् अनन्तभागेषु गणयति वा? अनन्तभागेषु गुणयति एव वा? आमाम्। अस्तु। अतः अणुचैतन्यानां बहुलम् इति उच्यते। अत्र बहुलानाम् अणुचैतन्यानां परमं बहुलम् इत्यतः एव अत्र समग्रतया चैतन्यम् इति उच्यते। चैतन्यम् अत्र बहुलानाम् इति, ब्रह्म चैतन्यमस्ति, तत्र बहुलानाम् अस्ति इति। पूर्वं दर्शितं यत् प्रत्येकम् अणुचैतन्यं कारणरहितम् अस्ति इति। अत्र कारणरहितम्, अनन्तरं निर्गुणत्वं, निराकारः, एतत् सर्वं ब्रह्मणः विशेष्यरूप चिन्तनमस्ति अत्र। इदानीम् अणुचैतन्यं कारणरहितमेव अत्र। तदेव ब्रह्म अपि यत् सर्वेषाम् अणुचैतन्यानां बहुलमस्ति तत् अनन्तमेव भवितुम् अर्हति। पूर्वमेव वयं दृष्टवन्तः एतत् अनन्तमेव अणुचैतन्यं ब्रह्म अणुचैतन्यं तत् अनन्तमेव इति। अत्र गणनं न कुर्मः एव। अणुचैतन्यानां बहुलता अनन्ता भवति एव, अतः अणुचैतन्यानां संख्या अनन्ता भवेत्। अत्र गणनकार्यं न कुर्मः, कर्तुं न शक्यते एव अणुचैतन्यानां विषये। अत्र प्रश्नः उदेति यत् कथं ब्रह्म सर्वेषाम् अणुचैतन्यानां बहुगुणम् अभवत्?
अत्र कारणरहितमस्ति, परन्तु तत् समये एव अणुचैतन्यानां बहुगुणम् अभवत् इति अत्र द्रष्टुं शक्यते एव। किं ब्रह्मणः पूर्वम् अणुचैतन्यानाम् अनन्तसङ्ख्या आसीत्? अत्र प्रश्नः उदेति। पूर्वं ब्रह्मणः अणुचैतन्यानाम् अत्र अनन्तसङ्ख्या भवति इति वयं ज्ञातुं शक्नुमः एतत् विषयेण। उत ब्रह्म स्वम् अनन्तभागेषु गुणयति। अत्र अणुचैतन्यमस्ति, अनन्तभागेषु अपि ब्रह्म स्वं गुणयति इति, अतः अणुचैतन्यानां बहुलम् इति उच्यते। अत्र संख्या किम् अस्ति इति गणनं न कुर्मः एव, अतः अत्र बहुलम् इति उच्यते अणुचैतन्यानाम् इति तत्र दत्तं महोदय। भगिनी, भवत्याः अत्र अस्मिन् परिच्छेदे किम् उक्तम् इति सम्यक्तया न अवगतवती इति भाति। अहम् एकवारं वदामि, परन्तु अत्र भवती वदतु, अत्र प्रश्नः कः, मूलप्रश्नः कः अत्र अस्मिन् परिच्छेदे? अत्र कथं ब्रह्म सर्वेषाम् अणुचैतन्यानां बहुगुणम् अभवत् इति। सर्वेषाम् इत्युक्ते सर्वजीवात्मा अस्ति अत्र। ब्रह्म सर्वेषाम् अणुचैतन्यानां चैतन्यरूपेण एव, एतदपि अणुरूपेण एव बहु गुणम् अभवत् इति, एतदेव अत्र प्रश्नः उदेति अत्र। हा, इत्युक्ते अत्र अस्तु अस्तु भगिनि, धन्यवादः। किञ्चित् अहं वदामि। अत्र अस्मिन् करपत्रे इदानीम् अयं संसारः कः इति विषयः अस्ति। इत्युक्ते इदानीं जगतः विषये वयं पश्यामः। तर्हि अत्र इदानीम् आदौ प्रश्नः आयाति। तत्र प्रश्नः आयाति इत्युक्ते तत्र अणुचैतन्यानि सन्ति, जीवात्मनः सन्ति खलु, जीवात्मनः सन्ति, ब्रह्म अपि अस्ति। तर्हि किं प्रथमम् आगतं? तत्र प्रथमं ब्रह्म आगतं वा अथवा प्रथमं जीवात्मा आगतः वा इति प्रश्नः, इति एव अत्र प्रश्नः अस्ति। इत्युक्ते अत्र किम् उक्तम् इति चेत् यानि अणुचैतन्यानि सन्ति तेषां समग्रतया ब्रह्म इति अस्ति वा, तेषां समग्रतया तत्र चैतन्यम् इति वयं वदामः। इत्युक्ते तत्र जीवात्मा इत्युक्ते यानि अणुचैतन्यानि सन्ति, अणुचैतन्यानि इत्युक्ते अत्र यद् बीजरूपेण अस्ति, अपि च यस्य व्यक्तीकरणं नास्ति, अपि च यस्य व्यक्तीकरणमपि अस्ति, द्वयोः अपि गणना। इत्युक्ते जीवात्मरूपेण, जीवात्मा यदा इति वदामः तदानीं तत्र शरीरं लब्धं, मनुष्यरूपेण शरीरं लब्धम्, अथवा पशुरूपेण शरीरं लब्धम्, अथवा जीवरूपेण शरीरं लब्धं, तादृशजीवात्मा। अपि च यः जीवात्मा बीजरूपेण अस्ति, इदानीम् एतावता तस्य व्यक्तीकरणं न जातं, तादृशजीवात्मा, यस्य व्यक्तीकरणं न जातः, तादृशजीवात्मा। द्वयोः अपि मिलित्वा, इत्युक्ते जगति यानि अणुचैतन्यानि सन्ति, व्यक्तीकृतानि अपि च अव्यक्तीकृतानि, द्वयोः अपि समग्रतया मिलित्वा वयं चैतन्यम् इति वयं वदामः। यथा ब्रह्मणः कारणं नास्ति, ब्रह्म कारणरहितं वर्तते, तथैव अणुचैतन्यमपि कारणरहितमेव अस्ति। अणुचैतन्यमपि कारणं रहितम् एव अस्ति ब्रह्म। तदर्थं तत्र ब्रह्म सर्वेषाम् अणुचैतन्यानां बहुलमस्ति। ब्रह्म अपि अनन्तं वर्तते, अणुचैतन्यमपि अनन्तमेव वर्तते। द्वयोः अपि कारणं नास्ति। चैतन्यानामपि संख्या अनन्ता एव वर्तते। तर्हि इदानीम् अत्र प्रश्नः अस्ति, तर्हि प्रथमं ब्रह्म आगतं वा अथवा प्रथमम् अणुचैतन्यम् आगतं वा इति अत्र अन्ततो गत्वा प्रश्नः अस्ति। इत्युक्ते ब्रह्मणः पूर्वम् अणुचैतन्यानाम् अनन्तसङ्ख्या आसीत् वा, अथवा तत्र प्रथमं ब्रह्म एव आसीत् प्रथमं, तस्य एव अनन्तरूपेण
तत्र डिविजन् अभवत् वा, तत्र विभागः अभवत् वा, प्रथमं ब्रह्म एव आसीत्, तस्य अणुचैतन्यरूपेण तस्य विभागः जातः वा इति प्रश्नः अत्र अस्ति। तर्हि जीवात्मा कारणरहितम् अकारणरहितः अस्ति इति पूर्वमपि अस्माभिः चर्चितं। परमपुरुषः ब्रह्म अपि कारणरहितम् इत्यपि अस्माभिः चर्चितं। तर्हि प्रश्नः अस्ति, किं पूर्वम् आगतं, जीवात्मा प्रथमतया आगतः वा अथवा ब्रह्म प्रथमतया आगतं वा इति प्रश्नः अत्र अस्ति। तस्य एव अत्र उत्तरम् अग्रे वयं पश्यामः। इदानीं विजया भगिनी अवगतं वा? आं महोदय। अस्तु, तर्हि किञ्चित् अग्रे गच्छामः। तर्हि सरला भगिनी अग्रिमं परिचयं स्वीकरोति वा? आं भगिनि। भगिनि अग्रे दृश्यते। अस्तु, पूर्वं व्याख्यातं यत् अणुचैतन्यं कारणरहितम् इति। प्रत्येकं व्यक्तेः एकम् अणुचैतन्यं वा आत्मा भवति। पृथ्व्याः इतिहासः तु विवृणोति यत् मनुष्याः कारणरहिताः न सन्ति इति। मनुष्याः पृथिव्यां प्रथमतया आगताः प्राणिनः अपि न सन्ति। सूर्यात् पृथ्वी निर्मिता। आदौ पृथ्वी केवलम् अग्निगोलकम् एव आसीत्। क्रमेण सा शीता जलपूर्णा अभवत्। ततः भूमिः प्रादुर्भूता। तदनन्तरं वनस्पति जन्तुः आजस्य निर्माणं जातं। तदनन्तरम् एव मनुष्याः व्यक्ताः अभवन्। अतः मनुष्याः स्व उत्पत्ति अर्थः पृथ्व्याः आश्रिताः सन्ति। अतः कारणरहिता इति वक्तुं न शक्यते। परन्तु जीवात्मा अथवा अणुचैतन्यं कारणरहितम् अथवा तस्य मनुष्यैः सह अस्तित्वम् आगन्तुं न शक्नोति। मनुष्येभ्यः पूर्वमपि जीवात्मनः अस्तित्वं स्यात्। अणुचैतन्यं मनुष्याणां विकासात् पूर्वमपि अवश्यम् एव आसीत्। अन्यथा कथं ते जीवात्मा अथवा अणुचैतन्यं प्राप्तुं शक्नुवन्ति स्म? मनुष्याणां सृष्टेः पूर्वं केवलं भूमा चैतन्यम् एव अणुचैतन्यस्य अस्तित्वं भवितुम् अर्हति। यत् भूमा चैतन्यम् अपि च अणुचैतन्यम् यतः भूमा चैतन्यम् अपि च अणुचैतन्यम् इति द्वौ अपि कारणरहितौ स्तः। अपि च भूमा चैतन्यं केवलं जीवात्मानां बहुगुणाः एव। मनुष्याणां सृष्ट्या अथवा विकासेन एव अणुचैतन्यं मनुष्येषु प्रतिबिम्बितम् आसीत्। भूमा चैतन्यं जीवात्मानां बहुलत्वेन तेषां पर्यायः भवति। एवं पश्यामः यत् अणुचैतन्यानाम् अनन्तसंख्या मूलतः पृथक् भागेषु न आसीत्। ब्रह्म असंख्यरूपेण अणुचैतन्येषु प्रतिबिम्बितवत्। अतः एव ब्रह्म सर्वेषाम् अणुचैतन्यानां बहुगुणम् इति उच्यते। एतेन अपि ज्ञायते यत् मनुष्याः केवलं भूमा चैतन्यात् एव स्वस्य अणुचैतन्यम् अथवा जीवात्मानं प्राप्नुवन्ति। अस्तु भगिनि, पङ्क्तिक्ष वदामि। अस्तु, पूर्वस्मिन् पाठे वयं दृष्टवन्तः अणुचैतन्यम् इति यत् जीवात्मा वयं वदामः इति कारणरहितमस्ति। तस्य कोऽपि कारणमस्ति। प्रत्येकव्यक्तेः एकम् प्रत्येकव्यक्तिः यत् वयं दृष्टवन्तः जीव न केवलं मनुष्य, जीव, पशु, पक्षी वा इति जन्तु अस्ति। सर्वेषु अणुचैतन्यम् इति आत्मा वर्तते। वयं यदि इतिहासम् इति पश्यामः तो पृथ्वी तस्य आदौ एक अग्नेः गोलकम् आसीत् इति सूर्यं यत् आसीत्
अग्निगोलकं यत् आसीत् तस्मात् यदि शीतम् अभवत् तदनन्तरं जलम् आगतः जलात् पृथ्वी पृथ्वी आगता इति तस्य एकं ब्रह्माण्डे यत् वयं पृथ्वी सूर्यं ये नक्षत्रा जलं वायु एते पश्यामः तेषाम् उत्पत्ति कथम् अभवत् इति दत्तमस्ति प्रथमं गोलकं अग्निगोलकं तस्मात् शीतं तदनन्तरं जलं तदनन्तरं भूमि इति यदि भूमि इति उत्पत्ति अभवत् तदनन्तरं शनैः शनैः तस्य एवोल्यूशन् इति यत् अभवत् तस्मात् वनस्पति प्रथमं तदनन्तरं जन्तु एक one cell इति भगिनी कथमिति यूनिसेल्युलर् आर्गानिस् इति एककोशिका जीवः एककोशिका तदनन्तरं बहवः कोशिका मल्टिसेल्युलर् जन्तवः इति आगतः तदनन्तरं वयं जानीमः यत् डार्विन्स् एवोल्यूशन् आसीत् वयं कथं दृष्टवन्तः इति अमीबा एम्फिबियन् तदनन्तरं वयं दृष्टवन्तः अमीबा यूनिसेल्युलर् तदनन्तरम् एम्फिबियन् तदनन्तरं डिसीस् तदनन्तरं वयं दृष्टवन्तः पशवः एनिमल् एण्ड् देन् मनुष्य इति वयं दृष्टवन्तः अस्माकं डार्विन्स् एवोल्यूशन् थियरी यत् वयं दृष्टवन्तः तथैव दत्तमस्ति वनस्पति जन्तु पशवः मनुष्या इति भवति एकमेकं व्यक्ति एकमेकं वयं जीव इति वदामः तस्मिन् एक अणुचैतन्यम् इति अस्ति अणुचैतन्यस्य प्रभावेन एव यत् जीव अस्ति तत् जीवितं भवति तस्य प्रभावः नास्ति तो जीवस्य कोऽपि महत्त्वं न भवति इति जीवत् नास्ति तत् इति विकासः यत् भवति अणुचैतन्यं मनुष्याणां विकासात् पूर्वमपि अवश्यम् अस्ति इति किं प्रथमम् आगतं जीव प्रथमम् आगतं वा अणुचैतन्यं प्रथमम् आगतम् इति दत्तम् अस्ति अणुचैतन्यं तु इति जीवस्य उत्पत्तेः आदौ अपि आसीत् इदानीमपि आसीत् भविष्ये अपि आगामिकाले अपि भविष्यति तो अणुचैतन्यं यद् ब्रह्म अस्ति तस्य कालातीतः अस्ति तत् जीवात्मा अणुचैतन्यमपि कालातीतः अस्ति इति एक अन्यबिन्दुः दत्तमस्ति अत्र इति मनुष्याणां सृष्टिः पूर्वं केवलं भूमाचैतन्य एव अणुचैतन्यस्य अस्तित्वं भवितुमर्हति यद् भूमाचैतन्यम् अपि च अणुचैतन्यम् द्वौ अपि कारणरहितो इति यथा इदानीम् अहम् उक्तवती इति न केवलं कालातीत अपि कारणरहित अपि अस्ति वयं दृष्टवन्तः प्रथमं भूमाचैतन्यमपि तत् प्रकृतिः यत् अस्ति तत् सुप्ता अस्ति तस्य कोऽपि न भवति तो भूमाचैतन्यं यत् अस्ति तत् अणुचैतन्यम् इति समान एव अस्ति अणुचैतन्यं भूमाचैतन्योः मध्ये इति भेदः नास्ति इति यत् अणुचैतन्यमस्ति तदपि भूमाचैतन्यमस्ति तो कथं वयं बहवः जीवात्मनः इति पश्यामः जगति इति कथं बहुलं कथं यथा पूर्वं परिच्छेदे वयं तत् आदौ किम् अस्ति जीवात्माम् आदौ अस्ति वा भूमाचैतन्यम् आदौ अस्ति किम् आदौ अस्ति वा बहुगुणा समग्र अनन्त जीवात्मा समग्र बहुलं यत् अस्ति तत् योजित्वा इति भूमाचैतन्यं भवति किं वस्तुतः किम् अस्ति इति प्रश्ने सति
तस्य उत्तरम् इदानीम् अपि वयं न दृष्टवन्तः किन्तु एकम् इति अन्य यत् अस्ति प्रतिबिम्बम् अस्ति यत् अणुचैतन्यम् अस्ति तत् भूमाचैतन्यस्य प्रतिबिम्बम् अस्ति तत् जीवस्य प्रकृतेः प्रभावेन यत् दृष्टवन्तः अहं महत्तत्त्वम् अहं तत्त्वं यत् चित्तम् अस्ति तत् तस्मिन् प्रतिबिम्ब अणुचैतन्यस्य प्रतिबिम्बं यदि आगच्छति तत् इति अणुचैतन्यमस्ति भूमाचैतन्यस्य प्रतिबिम्बं यथा वयं बहूनि पात्राणि जले बहुपात्राणि जलं स्थाप्य इति स्थापयामः तत् यत् सूर्यस्य प्रतिबिम्बम् आगच्छति सर्वेषु पात्रेषु यत् जलमस्ति तस्मिन् तस्य प्रतिबिम्बम् अस्ति वयं यत् प्रतिबिम्बम् अस्ति तत् वयम् अणुचैतन्य इव वयं वदामः किन्तु तत् सूर्यात् भिन्नं नास्ति तत् यत् प्रतिबिम्बम् अस्ति तत् सूर्यात् भिन्नं नास्ति भूमाचैतन्य अपि अणुचैतन्यम् एव समानम् अस्ति अपि अणुचैतन्यं बहवः न सन्ति इति एकमेव सूर्यम् अस्ति अणुचैतन्यं बहवः दृश्यते किन्तु इति केवलम् आभासः अस्ति किन्तु बहवः वस्तुतः न सन्ति इति साधु भगिनि आमां भगिनि आम् सम्यक् तर्हि इत्युक्ते समीचीनं भगिनि इत्युक्ते मनुष्याः कारणरहिताः इति वक्तुं न शक्यते मनुष्यैः कथम् आगतम् इति अस्माभिः पूर्वमपि दृष्टं तत्र डार्विनियन् एवल्यूशन् इत्याधारेण मनुष्याः आगताः इति अस्माभिः पूर्वमपि चर्चितं तर्हि प्रत्येकं मानवस्य आरम्भः अपि अस्ति अन्तः अपि अस्ति मनुष्याणाम् आरम्भः अस्ति मनुष्यः इति जातिरूपेण वयं पश्यामः चेत् तस्य आरम्भः अस्ति तर्हि परन्तु जीवात्मनः आरम्भः नास्ति जीवात्मनः कारणं नास्ति यथा ब्रह्मणः कारणं नास्ति तथा जीवात्मनः अपि कारणं नास्ति यदा वयं पृष्ठतः वयम् आरम्भतः वयं पश्यामः चेत् तर्हि सर्वस्य आधारः अन्ततो गत्वा ब्रह्म एव सर्वस्य आधारः अस्ति खलु इदानीं ब्रह्मणः आकाशः सम्भूतः आकाशात् वायोः अग्नेः आपः अभ्यः पृथ्वी इति तत्र क्रमः अस्ति तर्हि पृथ्वी यदा आगता तदनन्तरमेव मानवाः आगताः तत्रापि क्रमः अस्ति प्रथमं यदा पृथ्वी आगता तदानीं तत्र प्रथमं तत्र यथा भगिनी उक्तवती एककोशजीवाः तदनन्तरं सस्यानि अनन्तरं पशवः तर्हि अन्ततो गत्वा एव मानवाः आगताः तर्हि मानवानाम् आरम्भः तेषाम् अवश्यम् आरम्भः अस्ति परन्तु जीवात्मनः आरम्भः नास्ति तर्हि इदानीम् अस्य अर्थः कः इति चेत् मनुष्यात् पूर्वं जीवात्मा अवश्यमेव आसीत् वयं जीवात्मा इति सामान्यतया वयं वदामः यतोहि जीवात्मा न केवलं मनुष्येषु परन्तु अन्येषु प्राणिषु अपि वर्तते अन्येषु जीवेषु अपि जीवात्मा वर्तते तर्हि जीवात्मा मनुष्यात् पूर्वमपि आसीत् जीवात्मा पूर्वम् आसीत् पशुः वा भवतु पक्षी वा भवतु अथवा कीटः भवतु अथवा अन्य कोऽपि जीवः वा भवतु तस्य सर्वस्यापि आधारः अस्ति अथवा मनुष्यः भवतु यः कोऽपि जीवः भवतु तस्य आधारः अस्ति
तस्य आधारः अस्ति। इदानीं मनुष्यः इति वयं वदामः चेत् मनुष्यः सर्वत्र नास्ति, एकस्मिन् क्षणे एकस्मिन् काले एकत्र एव अस्ति। इत्युक्ते एकस्मिन् क्षणे एकस्मिन् काले सः एकं विषयमेव जानाति, सर्वं न जानाति, सः सर्वज्ञः नास्ति, सर्वत्र नास्ति। मनुष्ये यः जीवात्मा अस्ति, जीवात्मनः तस्य मनसा तस्य संयोगः अस्ति। तर्हि जीवः यदा मनुष्यः यदा नासीत् तदानीमपि जीवात्मा आसीत्। जीवात्मा सर्वदा आसीत्, बीजरूपेण आसीत्। यदा मनुष्यः आगतः तदानीं जीवात्मनः व्यक्तीकरणं जातं। तर्हि जीवात्मा अपि असङ्ख्यरूपेण जीवात्मा वर्तते। इत्युक्ते तत्र बीजरूपेण वर्तते अथवा तस्य व्यक्तीकरणं जातम्, इत्युक्ते मनसा तस्य संयोगः जातः मनुष्यशरीरे इति, अथवा पशुशरीरे वा भवतु, अन्यजीवस्य शरीरे एव भवतु। तर्हि तथा अस्ति। परन्तु एतेषां सर्वेषां जीवात्मनां समग्ररूपेण वयं ब्रह्म अथवा पुरुषः इति वयं वदामः। तर्हि परन्तु सर्वेषाम् अन्ततो गत्वा सामग्री का इति चेत् सामग्री सः पुरुषः एव सामग्री, ब्रह्म एव सामग्री अस्ति। तत्र प्रकृतिपुरुषः इति यत्र ब्रह्मणि अंशद्वयं वर्तते, प्रकृतिः पुरुषः इति। अस्मिन् जगति यद्यद् वर्तते सर्वेषां सामग्री तु ब्रह्म एव। तर्हि यदा वयं जीवात्मनः बहुलम् इति वयं वदामः, तर्हि अस्माकं विवक्षा का इति चेत् अस्माकं विवक्षा अस्ति यत् ब्रह्म एव अन्ततो गत्वा सामग्री अस्ति सर्वेषाम्, इत्युक्ते ब्रह्मणः एव सर्वम् आगतम् अस्ति। अन्ततो गत्वा पुरुषः एव सामग्री। पुरुषः अन्यस्मात् पुरुषः आगतः इति नास्ति, अन्यत् सर्वं पुरुषात् अन्यत् सर्वम् आगतमस्ति। यदि तत्र तण्डुलः अस्ति चेत् तण्डुलात् वयं तत्र किमपि अन्नं कर्तुं शक्नुमः। तण्डुलः नास्ति चेत् तदा अन्नं कर्तुं न शक्यते खलु। एवं ब्रह्म नास्ति चेत् अन्यत् किमपि न भवितुमर्हति। जगति अन्यत् सर्वं ब्रह्मणः अन्यत् सर्वम् आगतमस्ति। यदा वयं तण्डुलं स्वीकुर्मः, तत्र जलस्य योजनं कुर्मः, अपि च तस्य जलसंयोगेन तस्य क्वथनं भवति, तदानीं घटे तत्र अन्नं भवति। समानरीत्या इत्युक्ते जगति सर्वं तथैव अस्ति। इत्युक्ते पुरुषः तथा नास्ति, पुरुषस्य अन्यः आधारः नास्ति, पुरुषः एव अन्ततो गत्वा सर्वस्य आधारः अस्ति। तर्हि अन्ततो गत्वा पुरुषः एव सामग्री अस्ति, यस्मात् सर्वं निर्मितम् अस्ति। पुरुषः अन्यस्मात् आगतः नास्ति। परन्तु जीवात्मनः विषये तथा न वक्तुं शक्यते। जीवात्मा जीवस्य विषये, इत्युक्ते जीवात्मा नास्ति, तत्र मनुष्याः वा प्राणी वा यत्किमपि भवतु, तस्य विषये तु तथा न वक्तुं शक्नुमः। तस्य आरम्भः अस्ति। इत्युक्ते इदानीं जीवात्मनः विषये वयं पश्यामः चेत् सृष्टिचक्रे जीवात्मा इति तत्र पुरुषात् एव जीवात्मनः विभागः जातः अस्ति। पुरुषात् अत्र सृष्टिचक्रम् इति वयम् अग्रे किञ्चित् इतोपि विस्तृततया पश्यामः। सृष्टिचक्रे तत्र जीवात्मनः पुरुषात् जीवात्मनः विभागः जातः। इत्युक्ते जीवात्मा अपि पुरुषः अस्ति। इत्युक्ते समुद्रः अस्ति, समुद्रे जलं वर्तते। तर्हि तत्र एकः चषकः वर्तते इति चिन्तयतु। चषकः तत्र मनसः प्रतिनिधिरूपेण चषकः वर्तते। चषके यत् जलम् अस्ति तत् जलमेव जीवात्मा। तर्हि बहिः यत् जलम् अस्ति अपि च चषके यत् जलम् अस्ति, द्वयोः भेदः नास्ति। यदि तत्र चषकः नास्ति तदानीं तस्मिन् यत् जलम् अस्ति अपि च बहिः यत् जलम् अस्ति, द्वयोः भेदः नास्ति, द्वयोः मेलनम् एव भवति। तर्हि तत् जलं तस्य विभागः कथं जातम् इति चेत् सृष्टिचक्रे यदा तत्र क्रमेण किं भवति इति चेत् पुरुषस्य चैतन्यस्य विभागः जीवात्मरूपेण
भवति। तत्र जीवात्मा अपि पुरुषः एव, पुरुषात् भिन्नः नास्ति। जीवात्मा अपि ब्रह्म एव अस्ति, तदपि अनादि अनन्तसत्ता एव। तर्हि यदा तस्य विभागः भवति जीवात्मरूपेण, तदानीं तत्र मनुष्ये अपि जीवात्मनः मनसा तत्र संयोगः भवति। प्रत्येकस्मिन् मानवशरीरे जीवात्मा वर्तते, परन्तु जीवात्मा परमात्मा द्वयोः भेदः नास्ति। यथा भगिनी उक्तवती, जीवात्मा परमात्मा भिन्नं नास्ति। जीवात्मा बीजरूपेण वा भवति, अथवा यदा तस्य शरीरे तस्य स्थानं भवितुम् अर्हति। द्वयोः अपि जीवात्मा इत्येव वयं वदामः। द्वयोः अपि साम्यं वर्तते। बीजरूपेण जीवात्मा अस्ति, तदपि परमात्मा एव, अथवा एकस्मिन् शरीरे जीवात्मा अस्ति, तदपि परमात्मा एव। परन्तु जीवात्मा परमात्मनः विषये परमात्मनः शरीरम् अपेक्षितं नास्ति। परमात्मनः विषये शरीरस्य अपेक्षा न वर्तते, परन्तु जीवात्मनः विषये तत्र शरीरम् आवश्यकमस्ति व्यक्तीकरणार्थं, नो चेत् तत्तु बीजरूपेण एव वर्तते। अस्माभिः अत्र अस्मिन् वर्गे ये सन्ति तेषां सर्वेषामपि प्रत्येकस्मिन् एकः जीवात्मा अवश्यं वर्तते, यस्य संयोगः मनसा शरीरेण सह वर्तते। यथा तत्र अग्निः यथा अस्ति, अग्नौ यः दहनशक्तिः अस्ति तस्य पृथक्करणं न शक्यते, एवं जीवात्मा अस्माकं शरीरेण सह सम्यक्तया संयुक्तः अस्ति, तस्य पृथक्करणं न शक्यते यावत्पर्यन्तं मरणं न भवति। तर्हि इदानीं तत्र मनुष्यः तु प्रथमतया न आगतः। प्रथमतया तत्र सूर्य अग्निगोलकः आसीत्, तदनन्तरं क्षणैः तस्य शीतलं जातं, तदानीं जलरूपेण परिवर्तितं, तदनन्तरम् अन्ततो गत्वा पृथ्वी आगता। तत्पश्चात् क्रमेण विकासः जातः, एककोशिकजीवाः आगताः, तदनन्तरं सस्यानि आगतानि, तदनन्तरं पशवः आगताः, तत्पश्चात् एव मनुष्याः आगताः। मनुष्येषु अपि चैतन्यं वर्तते, परमात्मनः प्रतिबिम्बः मनुष्येषु अपि वर्तते। तर्हि मनुष्येषु चैतन्यं कथम् आगतम् इति चेत्, चैतन्यं पूर्वं पृथिव्यां स्यात्, तदानीमेव मनुष्येषु चैतन्यम् आगन्तुं शक्यते। तर्हि पृथिव्यां कथं चैतन्यम् आगतम् इति चेत्, तद् जलात् आगतं। जले कथं चैतन्यम् आगतम् इति चेत् तत्तु अग्नेः आगतम्। अग्नौ कथम् अस्ति इति चेत् तत्तु वायुतः चैतन्यम् आगतं। वायौ कथम् अस्ति इति चेत् अन्ततो गत्वा आकाशात् आगतम्। आकाशे चैतन्यं कथम् अस्ति इति चेत् वयम् अन्ततो गत्वा पश्यामः चेत् ब्रह्मणः चैतन्यम् आगतं। ब्रह्म एव परिवर्तितम्, आकाशरूपेण परिवर्तितं, वायुरूपेण परिवर्तितम्, अग्निरूपेण परिवर्तितं, जलरूपेण परिवर्तितम्, अनन्तरं तत्र पृथ्वीरूपेण परिवर्तितं। पृथ्वीतः तत्र मनुष्येषु चैतन्यम् आगतं। तर्हि तत्र सर्वेषाम् आधारः तु ब्रह्म एव अस्ति। ब्रह्मणः एव मनुष्येषु चैतन्यम् आगतम् इति वक्तुं शक्नुमः। अत्र कोऽपि प्रश्नः अस्ति वा? स्पष्टमस्ति वा? अतः एव वयं वदामः, ब्रह्म सर्वेषाम् अणुचैतन्यानां बहुगुणं वर्तते। इट् इस् अ मल्टिपल् आफ् आल् द अणुचैतन्यास्। अस्तु, तर्हि किञ्चित् अग्रे गच्छामः। प्रियभगिनी पठति वा? नमस्कारः भगिनी। मनुष्याः आरम्भहीनः न सन्ति, यतः तेषाम् उत्पत्तिः पृथिव्याः आश्रिताः अस्ति। यदि ते पृथिव्याः उत्पन्नाः सन्ति, तर्हि तेषां जीवात्मा अपि पृथिव्याः एव प्राप्तः स्यात्। ते अन्यस्याः सत्तायाः प्राप्तुं न शक्तवन्तः, अतः पृथिव्याम् अपि चैतन्यम् अवश्यं स्यात्।
यथा घृतं क्षीरात् प्राप्तुं शक्यते यतोहि घृतं क्षीरे विद्यते इत्यतः। तथैव पृथिव्यां जीवात्मा विद्यते, अन्यथा पृथिव्याः प्राप्तस्य मानवशरीरस्य जीवात्मा न भवितुमर्हति। घृतं क्षीरे भवति चेदपि यावत् मतनयन्त्रस्य सहायेन पृथक् न भवति तावत् घृतत्वेन परिचयः कर्तुं न शक्यते। तथैव जीवात्मा पृथिव्याम् अज्ञातः अथवा सुप्तः भवति। यदा मानवमनः तस्य प्रतिबिम्बार्थं निमित्तं भवति तदा एव जीवात्मा प्रतिबिम्बार्थं निर्मितं भवति। प्रतिबिम्बार्थं निर्मितं भवति तदा एव जीवात्मा प्रतीयमानः भवति। अतः पृथिव्याम् अपि चैतन्यं विद्यते इति स्वीकारणीयमेव। पृथिवीं सूर्यात् निर्मितम् अस्ति, तथा च सूर्यः केवलम् अग्निगोलकः अस्ति, यस्य अस्तित्वं मुख्यतया वायवीयभूते दृश्यमानानां केषाञ्चन वायूनाम् आश्रितं भवति। अतः सूर्यः स्वस्य अस्तित्वार्थं वायुभूतस्य अस्तित्वार्थम् आश्रितः, तस्मात् उत्पन्नः च अस्ति। तथैव वायुभूतम् आकाशभूतमाश्रितं, यतः यदि आकाशः नासीत् तर्हि वायोः अस्तित्वार्थं स्थानं न स्यात्। वायोः उत्पत्तिस्थानम् आकाशभूते प्राप्तुं शक्यते। आकाशभूतः एव स्रोतः अस्ति वायोः, सूर्यस्य पृथिव्याः ततः मानवस्य च। तो मनुष्यस्य आरम्भहीनता न अस्ति, तत्र उत्पत्तिस्थाने आरम्भहीनाः न सन्ति, इत्युक्ते तेषाम् आरम्भः वर्तते। आरम्भं मनुष्यस्य आरम्भम् अस्ति एव। तो मनुष्याः उत्पत्तिः पृथिव्याः आश्रितः भवति। अपि च यदि मनुष्यः पृथिव्याः यदि ते पृथिव्याः अत्र ते इति मनुष्याः किल, यदि ते पृथिव्याः उत्पन्नाः सन्ति, सो यदि मनुष्याः पृथिव्याः उत्पन्नाः सन्ति तर्हि तेषां जीवात्मा अपि पृथिव्याः एव प्राप्तः स्यात्। तो जीवात्मा अपि पृथिव्याः एव प्राप्तः कथं भवितुम् अर्हति भगिनी? स्थूलशरीरः तु पृथिव्याः उत्पन्नः भवति, किन्तु जीवात्मा अपि पृथिव्याः इत्येव अस्ति। इत्युक्ते पश्यतु, इत्युक्ते प्रथमतया केवलं ब्रह्म एव आसीत् खलु। ब्रह्मणः आकाशः सम्भूतः। ओके, फ्रम् ब्रह्म आकाश केम्, फ्रम् आकाश वायु, फ्रम् वायु अग्नि, अग्नेः आपः, फ्रम् वाटर, फ्रम् jalam came prithvi, and from prithvi the human beings emerged in kramena. Okay, first the single celled organisms, then plants, then animals, and then finally human beings evolved, right? So human beings have the chaitanyam, we have a jivatma. So where did this jivatma come from, right? It must have come from prithvi. But how did prithvi get this jivatma, right? It must have come from the previous element. How did the previous element come? We keep going backwards, so finally we come to akasha. So from akasha, in going through the different bhutas, prithvi gets it. And how did the akasha get? It is coming from brahma. So brahma himself manifested as this whole universe. He manifested as akasha, he manifested as vayu, he manifested as agni, he manifested as jalam, and then he manifested as earth, then he manifested as human beings. So how did the human beings get the chaitanyam?
it is from the previous element. So ultimately the source is Brahma. अवगम्यते वा? अस्तु भगिनि, मनुष्यशरीरं तु तथा निर्मितम् इति मया श्रुतं, पृथिव्याः वायु इति, किन्तु जीवात्मापि तथैव कृतम् इति। इत्युक्ते सर्वं ब्रह्म खलु, सर्वं ब्रह्म, सर्वं ब्रह्म, सर्वं इदं कल्विदं ब्रह्म। तर्हि तत्र इत्युक्ते ब्रह्म एव अस्ति, ब्रह्मणः एव सर्वं सृष्टं खलु, ब्रह्मणः एव सर्वं सृष्टं। तर्हि इदानीं तत्र तदर्थमेव अत्र उदाहरणं दत्तमस्ति। यदि तत्र क्षीरे यदि तत्र नवनीतं नास्ति चेत्, घृतं नास्ति चेत्, क्षीरे यद् घृतं नास्ति चेत् तर्हि घृतस्य पृथक्करणं कथं शक्यते? क्षीरे घृतं स्यात् तदानीं तस्य पृथक्करणं, मतनं यदा कुर्मः तदानीं तस्य पृथक्करणं भवति। क्षीरस्य मतनेन घृतस्य पृथक्करणं भवति। एवं तत्र पृथ्व्यां चैतन्यं नास्ति चेत् कथं तत्र मनुष्येषु चैतन्यं प्राप्तुं शक्यते? तर्हि पृथिव्यां चैतन्यम् अवश्यं भवेत्। पृथ्व्यां चैतन्यं कथम् आगतम् इति चेत् पूर्वस्मात् भूतात् आगतं। पूर्वस्मिन् भूते कथं चैतन्यम् इति चेत् साक्षात् ब्रह्मणः एव विवर्तितं, ब्रह्म एव विवर्तितम् एतादृशरूपेण। मेकिङ्ग् सेन्स्? आं भगिनि। तदेव यथा भवती एव उक्तवती। वदतु भवती वदतु। पृथिवी एव चैतन्यं दीयते मनुष्यस्य जीवात्मा आत्मन् किल किं वक्तुम् इच्छति? जीवात्माय न भवति, जीवात्मने, आत्मनि, जीवात्मनि पृथिवी चैतन्यं, पृथिव्याः चैतन्यमपि चैतन्यम् अवश्यं दीयते। यथा घृतं प्राप्तुं शक्यते चेत् प्रथमं क्षीरं भवति, क्षीरात् नवनीतम् उत्पन्नं, नवनीतात् घृतं, किन्तु नवनीतात् किञ्चित् परिवर्तनं करणीयं। वायु अग्नि, प्रथमं क्षीरस्य मतनम्, अनन्तरं नवनीतस्य अग्नि किं पाकं कृत्वा एव घृतं प्राप्तं। तथैव जीवात्मा अपि पृथिव्यां तथैव जीवात्मापि पृथिव्यां सप्तमी पृथिव्यां सुप्तः भवति, किन्तु स्वयं न जानाति पृथिवी आधारेण एव तत् अपि निर्मितं अस्ति इति, किन्तु भवति एव। मानवमनः अपि तथैव प्रतिबिम्बरूपेण एव निर्मितम् अस्ति। अतः पृथिव्याः प्रभावम् अपि तत्र अस्ति एव। न, प्रतिबिम्बरूपेण निर्मितमिति न, मानवस्य मनः जीवात्मनः प्रतिबिम्बार्थं निर्मितमस्ति। अस्माकं मनः वर्तते इति कृत्वा जीवात्मनः प्रतिबिम्बः अस्ति। मनः नास्ति चेत् जीवात्मनः प्रतिबिम्बः न भवति खलु। You have to think of everything as Purusha and Prakriti. Everything is Purusha and Prakriti. So we have only two, Purusha and Prakriti.
when the gunas of prakriti influence the purusha, then purusha appears as akasha. Then there in akasha also we have prakriti and purusha. Then again the gunas of prakriti influences akasha, then akasha becomes into vayu. Again in vayu also you have purusha and prakriti. The same way you keep going down to earth. What is earth? You have purusha and prakriti. That's all you have. Then when you have the human beings get that purusha from earth, because earth is nothing but purusha and prakriti. And when we look at human beings is nothing but purusha and prakriti. Everything in this world is nothing but purusha and prakriti. That's all. Just in different modified forms of purusha and prakriti. When the gunas of prakriti influence the purusha, he appears in all these various forms, these diverse forms. So everything ultimately what we see is only purusha and prakriti. Is it making sense? आम् इदानीं स्पष्टम् अभूत्. सो मानवमनः अपि प्रतिबिम्बार्थं जीवात्मा प्रतिबिम्बार्थं जीवात्मनः प्रतिबिम्बं निर्मितम् अस्ति. अतः पृथिव्यां चैतन्यमपि अस्ति, विद्यते इति स्वीकरणीयमेव. पृथिवी अपि चैतन्य वस्तु एव. पृथ्वी सूर्यातः निर्मितमस्ति. सूर्यः केवलम् अग्निगोलकः न, तस्य अस्तित्वमपि अग्नि आधारित अंशं अस्ति, अंशं नास्ति, अग्नि प्रतीकम् अस्ति सूर्यः अपि. सः सूर्यस्य सूर्यः अपि अग्नेः निर्मितमस्ति. न, अग्नेः निर्मितमिति न. सूर्यः इत्युक्ते अग्निगोलकमेव, अग्निस्वरूपमेव सूर्यः. सारी सूर्यः न, वायोः वायुभूतात् निर्मितम् अस्ति सूर्यः. सो तत् वायु आश्रितम् अस्ति अग्नि अपि. तथैव वायु अपि आकाशतत्त्वस्य आकाशतत्त्वम् आश्रितः अस्ति. तथैव आकाशम् अपि ब्रह्मणम् आश्रितमस्ति. अस्तु भगिनि. तर्हि तत्र वायु तत्र भ्रमणः नास्ति चेत् आकाशतत्त्वं न भवति. आकाशतत्त्वं नास्ति चेत् तत्र वायुतत्त्वं न भवति. वायुतत्त्वं नास्ति चेत् अग्नितत्त्वं नास्ति. अग्नितत्त्वं नास्ति चेत् पृथिवी तत्त्वं नास्ति. अतः एतानि सर्वाणि ब्रह्मणम् आश्रितः एव सन्ति. आकाशभूतः एव स्रोतः अस्ति. सो आकाशभूतः एव वायोः स्रोतः अस्ति. वायोः, सूर्यस्य, पृथिव्याः तथा मानवस्य च. एतत् किं भगिनि? इत्युक्ते ब्रह्म एव मूलस्रोतः अस्ति. हि इस् द सोर्स्. ब्रह्मणः आकाशः सम्भूतः. फ्रम् ब्रह्म आकाश केम्. फ्रम् आकाश वायु केम्. फ्रम् वायु अग्निः सूर्यः केम्. फ्रम् दि अग्नि आपः केम्, water came, and from water prithvi came, and from prithvi the human beings emerged. Tatah emerged. That's all. The source of everything is Brahma. But in between we have this akasha,
akasha appears like the source for all of these things, but ultimately the source for akasha is also brahma eva. इत्युक्ते अत्र क्रमस्य विषयः एव अस्ति. इत्युक्ते यथा क्षीरे घृतं भवति, परन्तु वयं द्रष्टुं न शक्नुमः खलु. क्षीरे घृतं द्रष्टुं न शक्नुमः, परन्तु यदा तस्य मतनं यदा क्रियते तदानीं तत्र किं तत्र घृतं लभ्यते खलु. घृतं लभ्यते, तस्मिन् अन्तर्भूतम् अस्ति, घृतं लभ्यते. एवं केवलम् अत्र क्रमः एव उल्लेखितः अस्ति. एवं मनुष्याः अपि, मनुष्यस्य आधारः कः इति चेत् मनुष्याः पृथ्वीतः आगताः मनुष्याः. अस्य विषये इतोपि अधिकं चर्चां कुर्मः. इत्युक्ते अत्र समग्रतया अत्र उच्यते. तर्हि मनुष्याः पृथ्वीतः आगताः. मनुष्येषु यद् चैतन्यं वर्तते तत् चैतन्यं कुतः आगतं? यदि पृथ्व्यां नास्ति तर्हि मनुष्येषु कथं प्राप्तुं शक्यते? तर्हि चैतन्यं पृथ्व्याम् अवश्यं स्यात्. तर्हि पृथिव्यां चैतन्यं कथम् आगतम् इति चेत् पृथ्वी कथम् आगता इति वयं पश्यामः चेत् तत् क्रमेण आगता अस्ति. जलात् आगता पृथ्वी. प्रथमं जलमेव आसीत्, तदनन्तरं तत्र पृथ्वी आगता, लेण्ड् आगता. जलं कथम् आगतम् इति चेत् तत्र पूर्वम् अग्निरूपेण आसीत्, तदनन्तरं तत्र जलरूपेण आगतम्. अग्निः कथम् आगतः इति चेत् पूर्वं तत्र वायुरूपेण आसीत्, तदनन्तरं जलम् आगतं. वायुः कथम् आगतः इति चेत् तत्र आकाशात् वायुः आगतः. आकाशः कथम् आगतः इति चेत् आकाशः स्वयं ब्रह्मणः आगतः इति वयं कार्यकारणभावं द्रष्टुं शक्नुमः. परन्तु अन्ततो गत्वा वयं पश्यामः चेत् ब्रह्मणः कारणं नास्ति. ब्रह्म कस्माच्चित् आगतम् इति वक्तुं न शक्नुमः इति वयं द्रष्टुं शक्नुमः. अत्र स्पष्टमस्ति वा भगिनि? स्रोतः इत्युक्ते किं महोदय? स्रोतः इत्युक्ते source. Akasha is the source for vayu, fire, earth, everything. And what is the source for akasha? Is coming from Brahma. Brahma is the ultimate source for everything. Brahma is the ingredient out of which everything is made. Brahma iti vayam vadamah prakritipurushah. Yad kimapi bhavatu nama asmin jagati sarvam brahmanah eva agatam. Prakritihi purushah. Purusha which is bound up by the gunas. Everything. That is why everything appears in different form and shape, because of the influence of the gunas. They appear in diverse forms, but ultimately everything is Purusha and Prakriti. The blade of grass is Purusha and Prakriti. The book in front of me is Purusha and Prakriti. The computer is Purusha and Prakriti. Everything is Purusha and Prakriti. That is all it is. Avagatam va bhagini? Priya bhagini? अस्तु महोदय, समीचीनमेव. अस्य विषये इतोपि किञ्चित् अग्रे मयापि न अवगतम्, इदानीम् अवगतं. स्रोतः पश्यतु. We can trace back the ethereal factor to be the source of the air, sun, earth, and then the human beings. So the ethereal factor is nothing but the akasha bhuta. Akasha bhuta is the source for all of the other bhutas. And what is the source of akasha bhuta? Is Brahma. Brahma is the ultimate source. स्थूलतः सूक्ष्मतर इति भवति. सूक्ष्म ब्रह्म सूक्ष्मतमं, तदनन्तरं यत् आकाश अस्ति तद् सूक्ष्म, तदनन्तरं भवति वायु यथा भवति. आकाशे केवलं शब्दं वयं श्रोतुं शक्नुमः. एकम् इन्द्रियम् एवं केवलं तस्य गृहीतं भवति. यदि वायुः अस्ति तत्र अधो सूक्ष्मं भवति. तत्र इन्द्रियं द्वयं स्पर्शमपि भवति, अपि तत्र वायुः वयं श्रोतुमपि शक्नुमः शब्दात्. तदनन्तरम् अस्ति तत् अग्नि, तत् इन्द्रियं त्रीणि भवति. चक्षुषा वयं द्रष्टुं शक्नुमः, तस्य स्पर्शमपि भवितुं शक्नोति, अपि तस्य शब्दमपि अस्ति. तदनन्तरम् अस्ति जलं.
जलं चत्वारि इन्द्रियाणि टेस्ट् अपि भवति जलस्य तर्हि स्वादं भवति पृथ्वी घ्राणम् अपि भवति पृथ्व्या तु इति स्थूलं भवति फ्रम् सटल् टु क्रूड् यत्र यत्र अधिकतन्मात्राणि भवन्ति तत्तु स्थूलं भवति यत्र तन्मात्राणि न्यूनानि तत्तु सूक्ष्मं भवति अपि रामायणे भगिनी इति अस्माकम् उदाहरणमस्ति यथा भगिनी पृष्टवती कथं पृथिव्यां मनुष्य आगच्छति यदि गौतम ऋषिः अभिशापं भवत् अहल्या इति शिलाखण्ड अभवत् यदा राम स्पर्शात् अहल्या सा पुनः स्त्रीरूपं तस्य आगतः तो इति केवलं न केवलम् इति कथा अस्ति अस्य ब्रह्म सर्वत्र अस्ति शिलाखण्डे पृथ्वी अपि अस्ति यथा हिन्दीभाषायां वयं वदामः कण कण में भगवान् इति इस्य उदाहरणम् अस्ति इति कथा एका कथा साधु समीचीनं भगिनि इत्युक्ते तत्र शिलाखण्डः अपि तत्र चैतन्यमेव शिलाखण्डरूपेण अस्ति तत्र स्थूलीकरणं तावत् जातं ततः क्षितितत्त्वरूपेण तद् शिलाखण्डः अस्ति सः शिलाखण्डः अस्ति खलु आम् आम् तथैव वयमपि न जानीमः कथम् अस्माकं विकासः अभवत् इति मनुष्यरूपेण वयम् अपि शिलाखण्डात् आगतः इति अत्र स्पष्टतया सम्यक्तया लिखितमस्ति अत्र बहु सम्यक् अस्ति अत्र सम्यक्तया अवगमनं न जातं चेत् एकवारम् आङ्ग्लभाषामपि पठन्तु पुनः अस्य विषये अग्रिमसप्ताहे अपि चर्चां कर्तुं शक्नुमः आङ्ग्लभाषायां यदस्ति तत् पठन्तु तथापि अवगमनं सम्यक् नास्ति चेत् पुनः एकवारम् अग्रिमसप्ताहे द्रष्टुं शक्नुमः अस्तु तर्हि अत्र स्थगनं कुर्मः धन्यवादः नमस्कारः धन्यवादः नमस्कारः धन्यवादः नमस्कारः